ॐ इन्द्रं वर्धन्तो अप्तुरः कृण्वन्तो विश्वमार्यम् अपघ्नन्तो अरावणः दयाया आनन्दो विलसति परः स्वात्मविदितः सरस्वत्यास्याग्रे निवसति मुदा सत्यनिलया इयं ख्यातिर्यस्य प्रकटसुगुणा वेदशरणा दयानन्दः स्वामी निगमपथगामी विजयताम् दयानन्दः स्वामी निगमपथगामी विजयताम्। ओम शांति शांति शांति। अंतर्राष्ट्रीय आर्य महासम्मेलनस्य शुभावसरे आर्य समाजस्य पवित्र वेद्यां समलंकृताः समुपस्थिताः अस्य राष्ट्ररक्षा सम्मेलनस्य अध्यक्षपादाः माननीयाः सन्तवर्याः आचार्य बलदेव महाभागाः सार्वदेशिक आर्य प्रतिनिधि सभायाः यशस्विनः प्रधानवर्याः श्री कैप्टन देवरत्न आर्य महाभागाः अस्य महासम्मेलनस्य संयोजकवर्यः परमादरणीयः ब्रह्मचारी राजसिंह आर्य महाभागः अस्य सम्मेलनस्य संयोजकवर्यः माननीयः श्री प्रकाश चंद्र आर्य महाभागः तथा च वेद्यां समुपस्थिताः समलंकृताः सर्वशास्त्र विचक्षणाः पंडितवर्याः धर्मधुरन्धराः वैदिक आचार्याः सन्यासीवृन्दाः सभागारे समुपस्थिताः विभिन्नेभ्यः देशेभ्यः समागताः सर्वे सज्जनाः धर्मप्रेमिणः सज्जनाः वैदिक धर्मानुरागिणः भ्रातरः भगिन्यश्च अद्य राष्ट्ररक्षा सम्मेलनम् अस्ति अतस्तु इत्यस्मिन् विषये अहं संस्कृत भाषायामेव 5 मिनिटानि पर्यन्तं वदामि। सर्वप्रथमम् अहम् इत्यस्मिन् सन्दर्भे कथितुम् इच्छामि यत् राष्ट्रस्य रक्षार्थं संस्कृतस्य का आवश्यकता विद्यते। राष्ट्रस्य रक्षार्थं वेदस्य किं रक्षार्थम् आवश्यकं विद्यते। संस्कृतस्य रक्षणं राष्ट्रस्य रक्षणं कथं भवेत्, वेदस्य रक्षणं राष्ट्रस्य रक्षणं कथं भवेत् इत्यस्मिन् प्रसंगे आर्यसमाजस्य कीदृशं योगदानम् अभवत् इत्यस्मिन् सन्दर्भेऽपि समय अंतर्गते अहं वक्तुमिच्छामि। भवन्तः ध्यानपूर्वकेण श्रूयन्ताम्। सज्जनाः, राज्रीदीप्तौ धातोः ष्टन् प्रत्यकृते सति राष्ट्रमिति शब्दः निष्पन्नः सञ्जातः। अर्थात् यत्र स्थाने जाज्वल्यमानाः सत्यप्रकाशकाः गुणाः विद्यन्ते सदाचारिणः निवसन्ति तस्य स्थानस्य नाम राष्ट्रमिति शोभनम्। संसारे विचारसञ्चारेण एतत् सूत्रम् अनुभूयते। यदि इदानीं विश्वमध्ये मानवता पवित्रता संरक्षणाय सत्यविद्यापूर्वकम् अन्याय वारणाय जनमात्रकल्याणाय च याश्च काश्च संस्थाः संस्थिताः विलसन्ति तासु सर्वासु संस्थासु आर्यसमाजः एका विशिष्टा संस्था विद्यते। अस्य संस्थापकः वैदिक धर्मधुरन्धरः आचार्यः महर्षि स्वामी दयानंद सरस्वती महाभागः विद्यते। 63 वर्षाणि पूर्वम् आदित्य तेजोधारी आदित्य ब्रह्मचारी महायोगी महर्षि स्वामी दयानंद सरस्वती अखंड भारत खंडे पाखंड खंडध्वजामुद्धनयत्। स सर्वकुरीति निवारणाय भारतस्य स्वराज्याय आर्य समाजस्य स्थापनाम् अकरोत्। यदि अस्माकम् आर्य समाजः न भविष्यत्
तदा भारतं कदापि स्वाधीन राष्ट्रमपि न भविष्यत्। वेदानां नामानि, श्री रामकृष्ण नामानि तथा शिखासूत्र नामानि च कोऽपि न ज्ञास्यत्। आर्येषु परस्परं स्पृश्य पृश्य भावना, उच्च नीच भावना, ईश्वर स्थाने मिथ्या मूर्ति पूजा प्रथा प्रचलिता आसीत्। तत्र सर्वत्र सुधाराय वैदिक क्रांतेः पांचजन्य महाशंखमुच्चर दधमे तेन पाखंडी वर्गे धूर्तवंचक वर्गे तथा वेद वेदरी वर्गे च हाहाकार उत्थितः। अस्माकं संस्कृतिः संस्कृतं विद्यते। का संस्कृतं? किं संस्कृतं विद्यते? अस्माकं संस्कृति का? जना कथयन्ति संस्कृतं तु कठिनं, किन्तु अहं सिद्धं करोमि संस्कृतं न तु कठिनम् अपि तु संस्कृतम् अत्यन्तं सरलं विद्यते। संस्कृत भाषा अत्यन्ता सरला विद्यते। अहम् एकम् उदाहरणं ददामि। हिंदी भाषायां कथयामि, मैं घर जाता हूं। अस्य वाक्यस्य अनुवादः मया कृतः। अहं गृहं गच्छामि संस्कृत भाषायां। यद्यहम् इच्छामि हिंदी भाषा दृष्ट्या घर हूं जाता मैं अशुद्धं विद्यते, जाता हूं घर में अशुद्धं विद्यते, घर हूं जाता मैं अशुद्धं विद्यते। कथम? हिंदी भाषायाः एकः सिद्धिनियमः वर्तते यत् सर्वप्रथमं कर्ता तदुपरांत कर्म तदुपरांत क्रिया आयाति। न तो परिवर्तनशीला भाषा हिंदी भाषा आर्य भाषा वा एका रूढ़ा गतिः विद्यते। अनेन प्रकारेण आंग्ल भाषा दृष्ट्या अहं पश्यामि, आई गो होम, यद्यहम् इच्छामि गो आई होम तर्हि अशुद्धं जायते। होम गो आई अशुद्धं जायते, आई होम गो अशुद्धं जायते। आई गो होम एषः सिद्ध नियमानुसारम् इदं वाक्यं शुद्धं भवति। संस्कृत भाषा दृष्ट्या अहं वदामि, अहं गृहं गच्छामि, गच्छामि अहं गृहं, गृहं गच्छामि अहं, गृहं अहं गच्छामि। सर्वाणि वाक्यानि शुद्धानि सन्ति, न कानिचित् शुद्धानि विद्यन्ते। अतस्तु संस्कृतं तु सरलं विद्यते, सर्वाधिकं सरलं विद्यते। संस्कृत भाषा सर्वाधिका कठिना न तु अपि तु अत्यन्ता सरला भाषा विद्यते, महत्वपूर्णा भाषा विद्यते। अस्माकं सर्वेषां ग्रन्थानाम् आधारः संस्कृत भाषा विद्यते। अतस्तु वेदे को वेदः? वेदस्य अर्थः ज्ञानम्, ईश्वरीय ज्ञानम् इति वेदः। महर्षि स्वामी दयानंद सरस्वती महाभागः स्व ऋग्वेदादि भाष्य भूमिकायां वेद विषय विचारे इत्थं विचारं कृतवान् अस्ति। विदन्ति जानन्ति विद्यन्ते भवन्ति, विन्दते लभन्ते विन्दन्ते विचारयन्ति सर्वा सत्याः येषु ते वेदाः कथ्यन्ते। अर्थात यस्मिन् ग्रन्थे विचारः विद्यते, यस्मिन् ग्रन्थे सत्ता विद्यते, यस्मिन् ग्रन्थे लाभः विद्यते, यस्मिन् ग्रन्थे बहूनि प्रकाराणि बहुविधानि सद सदा बहूनि विधानानि गुणानि विद्यन्ते। तेषां सर्वेषां गुणानाम् आधारः वेदः इति कथ्यते। सज्जनाः, वेदे वाक्यमस्ति राष्ट्रं प्रति, वयं राष्ट्रे जागृयाम पुरोहिताः, अर्चन्ननु स्वराज्यं यते महि स्वराज्ये, ओम राष्ट्रदा राष्ट्रमे दत्त स्वाहा। एताः बहवः ओम ओम उदाहरणाः, एषा बहवः नानाविधाः सन्ति। एतद्वारा अहं कथयामि यत् राष्ट्रस्य रक्षणं, संस्कृतस्य रक्षणम् आवश्यकं विद्यते। राष्ट्रस्य रक्षणं, वेदस्य रक्षणम् अति आवश्यकं विद्यते। तथा आर्यसमाजस्य योगदानमपि असमरेत्। एतद्वारा इति कथयित्वा संक्षिप्त कार्यक्रमे अहं स्वभाषणं समाप्तं करोमि, विरमामि। ओम शान्तिः।